अस्मिन् कथा समयः वयं कथां शृण्मः वा इदानीं वयं बालकाः बालिकाः उत्साहेन कथां शृण्मः एकः कालिभक्तः एकः कालिभक्तः सः संस्कृतप्रियः संस्कृतं पठितुं तस्य मनसि बहु इच्छा अस्ति स्थालिका अस्ति स्थालिकायां स्थापयति छुरिका अस्ति
छुरिकां स्वीकरोति फलं कर्तयति छुरिकां स्वीकरोति फलं कर्तयति फलं कर्तयति सुगन्धः मधुरफलं बहु पक्वफलं पक्वमस्ति सुगन्धः बहु सम्यक् अस्ति जिह्वातः जलम् आगच्छति एकखण्डम् अहं स्वीकरोमि कः जानाति मम यजमानः नास्ति बहिः गतवान् अहम् एकं खण्डं स्वीकरोमि खादतु इति सः एकं खण्डं स्वीकरोति मुखे स्थापयति सम्यक् बहु रुचिकरमस्ति ओ बहु रुचिकरफलमस्ति इतोपि एकं कः जानाति फलद्वयमस्ति एकं खण्डं पुनः एकखण्डं स्वीकरोति तस्य मनसि बहु इच्छा इतोपि अधिक इच्छा अन्येकं अन्येकं स्ता ईदृशम् एकं फलं पूर्णं खादितं पूर्णं खादितवान् इदानीं मनसि प्रीतिः अस्ति इतोपि एकफलमस्ति किल कर्तयित्वा स्थापयामः चेत् कः जानाति फलद्वयं वा एकं वा अस्तु अहं कर्तयामि कर्तयति इतोपि अधिकसुगन्धं परतः आगच्छति गन्धम् अस्ति उत्तममस्ति वा मधुरमस्ति वा इति खादित्वा पश्यति एकखण्डं स्वीकरोति मुखे स्थापयति पुनः एकखण्डं स्वीकरोति मुखे स्थापयति पूर्णफलद्वयं समाप्तम् इदानीं फलद्वयं कुत्र अस्ति उदरे अस्ति सेवकस्य उदरे फलद्वयम् अस्ति इदानीं मनसि भीतिः फलद्वयमपि नास्ति मनसि भीतिः अस्ति इदानीं यजमानः मित्रेण सह आगच्छति आगच्छतु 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 फलद्वयमस्ति अहं ददामि ईश्वरस्य प्रसादं कालिमातुः प्रसादं वयं खादामः चेत् निश्चयेन संस्कृतज्ञानं वयं प्राप्नुमः आगच्छतु आगच्छतु इति प्रार्थयति अन्तः इदानीं किम् अभवत् इत्युक्ते मित्रस्य दूरवाणी ट्रिङ्ग् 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 शब्दं एकनिमिषं कः हलो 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 इति वदति वा हरि ओं हरि ओं सर्वं न शृणोति इफ् सिग्नल् नास्ति बहिः गत्वा आगच्छामि निमिषद्वयम् अहम् आगमिष्यामि सः गच्छति बहिः गच्छति दूरवाणी सम्भाषणं तत्र दूरवाण्या सम्भाषणं सः करोति इदानीं यजमानः पृच्छति हे सेवकः फलद्वयं कर्तितवान् वा आनयतु आनयतु इति इदानीं सः किं करोति सेवकः वदति यजमान छुरिका तीक्ष्णा नास्ति कर्तयितुं कष्टमस्ति तीक्ष्णा नास्ति वा पृष्ठभागे गच्छतु तत्र तीक्ष्णं करोतु गच्छतु अहं न जानामि कथं तीक्ष्णां करोमि अहं न जानामि इति सः वदति ददातु मम समीपे इति यजमानः छुरिकां स्वीकरोति गृहस्य पृष्ठतः गच्छति गृहस्य पृष्ठतः गच्छति गृहस्य पृष्ठतः शिला अस्ति शिला शिलाखण्डः तत्र तु शिला अस्ति शिला अस्ति सः किं करोति तीक्ष्णम् ईदृशं सः तीक्ष्णं करोति इदानीं मित्रस्य सम्भाषणं समाप्तं सः आगच्छति आगच्छति सेवकः पृच्छति भवान् किमर्थम् अत्र आगतवान् मम मित्रं माम् आहूतवान् किमर्थम् इत्युक्ते फलद्वयं कालिमातुः प्रसादमस्ति अहं ददामि खादति चेत् संस्कृतज्ञानं प्राप्नोति इति सः उक्तवान् तदर्थं फलं खादितुं प्रसादं स्वीकर्तुम् अत्र आगतवान् इति सः उक्तवान् भवान् आगतवान् अत्र मम यजमानः कालिभक्तः भवान् जानाति किल अहं जानामि मम मित्रमेकः कालिभक्तः अहं जानामि कर्तव्यं ओ भवान् न जानाति प्रतिशुक्रवासरे सः पूजां कालिपूजां करोति तस्मिन् समये एकैकं गृहम् आह्वयति आनयति
किं करोति पूजा समये तस्य कर्णद्वयं कर्तयति कालिमाति समर्पणं करोति पूजा समये ईदृशमेव करोति मम मित्रं तादृशं न करोति इति सर्वदति मम विश्वासः नास्ति वा मम वाक्ये अत्र स्वयं भवान् एव पश्यतु तत्र पृष्ठतः सः किं करोति पश्यतु तत्र यजमानः किं करोति तीक्ष्णां तीक्ष्णां करोति पृष्टवान् तस्य मनसि इदानीं सन्देहः तीक्ष्णां करोति फलद्वयं कथयितु वा मम कर्णद्वयं कथयितु वा अहं न जानामि किमर्थं कष्टम् अहं गच्छामि इति सः बहिः धावति तस्मिन् समये यजमानः आगच्छति ए मित्र मित्र तिष्ठतु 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 अहं गच्छामि इति सः गच्छति इदानीं सेवकः स्वीकृत्य पृच्छति फलं कुत्र भवतः मित्रं स्वीकृत्य फलद्वयं सः धावति पृष्ठभागे छुरिका छुरिकया सह सः गच्छति तिष्ठतु तिष्ठतु द्वयमस्ति किल एकं न न एकं सः धावति सुरक्षितः तस्य स्थानमपि किमपि सूचना